तस्याग्रतस्तथा काली शूलपातविदारितान् खट्वाङ्गपोथितांश्चारीन्कुर्वती व्यचरत्तदम् कमण्डलुजलाक्षेपहतवीर्यान् हतौ जसः ब्रह्माणि चाकरोच्छत्रून् येन येन स्म धावति माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी कौमारी तथा शक्त्यातिकोपना ऐन्द्रीकुलिशपातेन शतशो दैत्यदानवाः पेतुर्विदारिताः पृथिव्याम् रुधिरोघः प्रवर्षिणः तुण्डप्रहारविध्वस्तादंष्ट्राग्रक्षतवक्षसः वाराहमूर्त्या न्यपतंश्चक्रेण च विदारिताः न खैर्विदारितांश्चान्यान् भक्षयन्ति महासुरान् नारसिंही च चाराजौ नादापूर्णदिगम्बरा चण्डाट्टहासै रसुरा शिवदूत्यभेदूषिताः पेथुः पृथिव्याम् पतितांस्तांश्च खादाथ सा तदा इति मातृगणम् क्रुद्धम् मर्दयन्तम् महासुरान् दृष्ट्वाभ्युपायैर्विविधैर्नेशुर्देवारिसैनिकाः पलायनपरान् दृष्ट्वा दैत्यान् दैत्यान्मातृगणार्दितान् योद्धुमभ्याययौ क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्यान्तत्प्रमाणो महासुरः युयुधे स गदापाणिरिन्द्रशक्त्या महासुरः ततश्चैन्द्रि स्ववज्रेण रक्तबीजमताडयत्